दीपक्रमो दीपकय पुण्यश्रवणकीर्तनः सन्यासकृच्छमशान्तो निष्ठाशान्तिपरायणो श्रीवत्सवक्षा श्रीवास श्रीपति श्रीवराम्बरः श्रीनिवास श्रीनिधि श्रीनिवामनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः वत्ससर्गसरानन्दो नन्दिज्योतिगणेश्वरः विश्वानचिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो पितविक्रमः शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशवारिः कामदेवः कामपालः कामिका ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मा महादेश महोरगः महाक्रतुः महायज्ञो महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं सुतस्तोत्रारणप्रियः पूर्णः पूरयिता पुण्य पुण्यकीर्तनामयः करो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनारि सत्यते सत्कृते सत्ता सत्भूते सत्परायणः सोरसेनो युष्येता सन्निवासा सुयामुनः भूतावासो वासुदेव सर्वासिनिलयो नरः दर्पः दर्पदो दुर्गो दुर्धरोगापराजितः विश्वमूर्ते महामूर्ते दीप्तमूर्ते मूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्ति सदाननः एकैकसवकण्यक्तफलमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो देवाङ्गो वराङ्गश्चन्दनाङ्गरी वीरः विषमशून्यो गुणाशीलचरच्चरः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृ सुमेधा मेधो धन्या सत्यमेधादराधनः सर्वभागीश्वरेश्वरः महाहृदो महाभक्तो महाभूतो महानिधिः न्यग्रोधो दुम्बरो स्वस्थचाणूरान्द्रनिषूदनः सहस्राब्दे सप्तदिक्वा सप्तैराघो चिन्तो भयकृद्भयनाशः बृहद्बृहस्थूलो गुणनिर्गुणो महान् अधृतस्वधृतस्याश्च प्राग्वंशो वंशवर्धनः